अधुना सप्तम पाठस्य सुभाषितं पठामः। प्रथमं सुभाषितम् अस्ति सत्यं तपो ज्ञानम् अहिंसतां च विद्वत् प्रणामं च सुशीलतां च एतानि यो धारयते स विद्वान् न तत्र शास्त्राध्ययनं हि कारणम्। एकः प्रश्नः अत्र कृतः, विद्वान् कः अस्ति? यः शास्त्राणाम् अध्ययनं करोति किं सः एव विद्वान्? तस्य प्रश्नस्य उत्तररूपेण एषः श्लोकः कथितः अस्ति। पूर्वं वयं पदविभागं पश्यामः, पदविभागस्य कृते सन्धिविच्छेदमपि पश्यामः। अत्र सन्धियुक्तानि पदानि सन्ति। तपो ज्ञानम् अहिंसताम्, तत्र वर्तते तपः ज्ञानम् अहिंसताम्। यो धारयते, यः धारयते, शास्त्राध्ययनं, शास्त्र अध्ययनम्, अतएव अत्र संधि। पुनः विद्वत् प्रणामम् इति संयोगरूपेण अपि तत्र वयं पश्यामः, विद्वत् प्रणामम्। अधुना वयं स्वपुस्तके पदच्छेदं पश्यामः, पदविभागं पश्यामः। सत्यं तपः ज्ञानम् अहिंसतां च विद्वत् प्रणामं च सुशीलतां च एतानि यः धारयते सः विद्वान् न तत्र शास्त्राध्ययनं हि कारणम्। अधुना वयं शब्दार्थं पश्यामः। अत्र लिखितमस्ति अन्वयार्थः इति। यह जो सत्यम सत्य को, तपः तप को, ज्ञानम ज्ञान को, अहिंसताम अहिंसा को, विद्वत् प्रणामम विद्वत् प्रणाम को, च और सुशीलताम सुशीलता को, सुव्यवहारमिति, एतानि इन सब को धारयते धारण करता है, सह विद्वान वह विद्वान है, तत्र वहाँ अस्मिन् संदर्भे इति शास्त्राध्ययनम, शास्त्र का अध्ययन न कारणम, कारण नहीं है। वयम् अन्वयं पश्यामः। सः एव विद्वान् अस्ति। यद्यपि श्लोके अस्ति पदं न दत्तं, परन्तु वयम् अध्याहार रूपेण आनयामः, अतएव अत्र अस्ति अपि वयं योजयामः कोष्ठके। सः एव विद्वान् अस्ति यः सत्यं तपः ज्ञानम् अहिंसतां च विद्वत् प्रणामं च सुशीलतां च एतानि धारयते। यह धारयते, जो धारण करता है, व्यवहार में लाता है। अत्र धारण धारयते, धारण करता है इत्यनेन कः विप्रायः व्यवहारे आनयति। यह जिसके व्यवहार में ये बातें आ जाती हैं, सह एव विद्वान वही विद्वान है। कौन सी बातें? किम किम? तदा उत्तरम अस्ति सत्यम। सत्य अर्थात सह एव विद्वान अस्ति यह सत्यम वदति। सह एव विद्वान अस्ति यह तपः करोति, सत्यम तस्य व्यवहारे आगच्छति। तपः करोति सह ज्ञानम, सदैव ज्ञानशीलः, ज्ञानं प्राप्तुमेव प्रयासं करोति, अध्ययनशीलः भवति। अहिंसतां च अर्थात कस्यापि हननं न करोति, वाण्यापि अन्यथापि, वाणी और शरीर के द्वारा किसी की कोई हानि नहीं करता, वह अहिंसा मानी जाती है। हिंसां न करोति अहिंसा, यह अहिंसकः अस्ति, हिंसां न करोति। पुनः विद्वत् प्रणामम् अर्थात ये जना विद्वांसः सन्ति, गुरवः सन्ति, ज्ञानिनः सन्ति, तेषां कृते सदैव नतमस्तकः भवति। यह मनुष्यः
विदुषां कृते नतमस्तकः भवति सदैव तत्र नम्रतां प्रदर्शयति इति भावः। सुशीलतां च तथा च तस्य जीवनं सदैव नम्रतायुक्तः भवति, नम्रः भवति, यः सुशीलः अस्ति, तस्य व्यवहारः बहु सम्यक् अस्ति इति भावः एतानि धारयते। अतः सः एव विद्वान् यः सत्यं वदति, तपः करोति, ज्ञानं प्राप्नोति, अहिंसताम् आचरति, विदुषां कृते प्रणामं करोति, पुनः च व्यवहारशीलः भवति, सम्यक् तस्य चरित्रं बहु सम्यक् अस्ति, अनेन प्रकारेण यह जनः भवति सः एव विद्वान्, वही विद्वान् है। स कथयति अस्मिन् संदर्भे, इस संदर्भ में, तत्र अर्थात अस्मिन् संदर्भे, विद्वान कौन है इस संदर्भ में? शास्त्राध्ययनम ही कारणम, न केवल शास्त्रों का अध्ययन ही कारण नहीं है कि कोपि बहुशास्त्राणि पठति अतएव स विद्वान्, विद्वतायाः कारणं शास्त्राणाम् अध्ययनं न, अपितु एतानि तत्त्वानि सत्यं, तपः, ज्ञानम्, अहिंसा, गुरूणां कृते सम्मानम् इति, सम्यक् व्यवहारः इति, एतानि तत्त्वानि विद्वत्तायाः तत्तु लक्षणानि सन्ति। केवलं शास्त्राणाम् अध्ययनम् एव विद्वत्तायाः चिह्नं न अस्ति इति अस्य सुभाषितस्य भावः। एषः एव सुभाषितेन कथ्यते। अधुना सप्तम पाठस्य द्वितीयं सुभाषितं पठामः। अतीव सुंदर रूपेण उक्तमस्ति। करे श्लाघ्यस्त्यागः शिरसि गुरुपाद प्रणयिता, मुखे सत्या वाणी विजयी भुजयोर्वीर्यमतुलं, हृदि स्वच्छावृत्तिः श्रुतमधिगतं च श्रवणयोः, विनाप्यैश्वर्येण प्रकृति महतां मंडनम इदम्। अतीव सुंदर रूपेण उक्तमस्ति कि ये जना महात्मनः भवन्ति, महाजनाः सन्ति, सज्जनाः सन्ति, तेषां मंडनं किम्, अलङ्करणं किम्, किं ते स्वर्णस्य आभूषणानि धरन्ति इति, अथवा किंचित अन्यत् अस्ति। अतएव सुंदर रूपेण उक्तमस्ति, न आभूषणानि न अन्यानि वस्तूनि सन्ति। कानि कानि तानि वस्तूनि सन्ति, के ते अलङ्कारा इति वयम् अस्मिन् श्लोके पठिष्यामः। तस्मात् पूर्वं पश्यामः कानि पदानि सन्ति अस्मिन् श्लोके। तस्मात् पूर्वं पुनः सन्धिच्छेदं पश्यामः। श्लाघ्यस्त्यागः, श्लाघ्यः त्यागः, भुजयोर्वीर्यमतुलं, भुजयोः वीर्यम् अतुलं, विनाप्यैश्वर्येण, विना अपि ऐश्वर्येण। अत्र संधि विच्छेदः, पुनः संयोगः अपि अस्ति। अत्र मंडनम् इदं, मंडनम् इदं, श्रुतम् अधिगतं, श्रुतम् अधिगतम् इति। अधुना वयं पुस्तके लिखितं पदविभागं पश्यामः। करे श्लाघ्यः त्यागः शिरसि गुरुपाद प्रणयिता, मुखे सत्या वाणी विजयी भुजयोः वीर्यम् अतुलं, हृदि स्वच्छा वृत्तिः श्रुतम् अधिगतं च श्रवणयोः, विना अपि ऐश्वर्येण प्रकृति महतां मंडनम् इदम्। अधुना वयम् अन्वयार्थं पश्यामः। अन्वयार्थ अर्थात अत्र अन्वयः अपि अस्ति एक प्रकारेण, पुनः अर्थः अपि प्रतिपददृष्ट्या तत्र वर्तते। यद्यपि वयम् अत्र अन्वयमपि द्रक्ष्यामः, परन्तु अत्र एकवारं शब्दार्थदृष्ट्या पश्यामः। करे हाथ में, अस्माकं हस्तयोः। श्लाघ्यः प्रशंसनीयः, त्यागः गुरुपाद प्रणयिता, गुरोः पादयोः,
प्रणयिता, नम्रः, झुका हुआ, गुरु के चरणों में झुका हुआ। शिरसि, सिर में, शिरस में सह विभावः, मुखे, मुख में अथवा मुख पर। सत्यावाणी, सत्यवाणी, भुजयोः, दोनों भुजाओं में या दोनों भुजाओं का। विजयी अतुलम वीर्यम, विजय पूर्ण अतुलित शक्ति, विजय पूर्णा अतुलित शक्ति। हृदय, हृदय में। स्वच्छावृत्ति, स्वच्छ वृत्ति। च, और। श्रवणयोः, दोनों कानों के। विना अपि, बिना भी। इदम, यह। महताम, महात्माओं के। प्रकृति मंडनम, प्रकृति प्रदत्त भूषण इति भावः अस्ति यत्र। अत्र वयं पश्यामः, अन्वयं पश्यामः यदि, करे श्लाघ्यः त्यागः। यस्य मनुष्यस्य करे अर्थात हस्तयोः त्यागः अस्ति, त्यागं करोति सः, स्वार्थी न अस्ति, अन्येषां कृते कार्यं करोति, सः अपि त्यागः श्लाघ्यः, प्रशंसनीयः। स सदैव प्रशंसनीय रूपेण कार्यस्य करणे निमग्नः भवति। करे श्लाघ्यः त्यागः, यस्य हस्ते प्रशंसनीयः त्यागः अस्ति, त्यागयुक्तः यः सः जनः। शिरसि, गुरुपाद प्रणयिता, शिरसि, तस्य शिरसि सदैव गुरुं प्रति नम्रता भवति। सः नम्रता युक्तः गुरुपादं प्रति इति। अन्येषां जनानां कृते अपि सः करोति, परन्तु विशेषतया गुरुपाद प्रणयिता, गुरोः पादयोः प्रणयिता इति। यः गुरोः पादयोः सदैव शिरः स्थापयति इति भावः। मुखे सत्यावाणी, यस्य मुखे सदैव सत्यावाणी अस्ति, सत्यं वदति यः सः। भुजयोः अतुलं विजयी वीर्यं, भुजयोः, बाहुमध्ये बलम् अस्ति। कीदृशम्? अतुलम्, अत्यधिकम्, अतुलनीयं। पुनः विजयी, विजय पूर्णम् इति। विजय प्राप्तुं यः सदैव तत्परः भवति। हृदय स्वच्छावृत्ति, यस्य हृदय स्वच्छावृत्ति वर्तते, कपटं न अस्ति। सरलः यः, सरलता यस्य हृदय तत्र वर्तते। श्रवणयोः अधिगतं श्रुतं च, सदैव ज्ञानयुक्त वार्तां शृणोति। श्रवणयोः कर्णयोः अधिगतं श्रुतं, यत् किंचित् सः वेदवाक्यानि श्रुतवान्, ज्ञानं प्राप्तवान्, सदैव पुनः अवगतवान्, अधिगतं, सम्यक् रूपेण यः अवगतवान्, यः जनः एतादृशः भवति। ऐश्वर्येण विना अपि, अधुना तस्य करे कङ्कणं न, किमपि उपरि अपि आभूषणं न, कंठे अपि आभूषणं न, भुजयोः अपि स्वर्ण आभूषणं न, अर्थात सः स्वर्ण द्वारा सज्जितः न। अतः ऐश्वर्येण विना अपि, आभूषणेन विना अपि। ऐश्वर्य अत्र आभूषण, स्वर्ण आभूषण इति भावेन तत्र पदम इदम अस्ति एव। ऐश्वर्येण विना अपि प्रकृति महताम इदम मंडनम अस्ति। प्रकृति द्वारा स्वयमेव तादृशानां जनानां कृते मंडनम अर्थात सज्जा एक प्रकारेण तत्र अलंकरणम इति भावः। सः तत् अलंकरणम तस्य जनस्य कृते दत्तम, अर्थात कृत्रिम आभूषणानां स्थाने सः प्राकृतिक रूपेण एतानि आभूषणानि स्वीकरोति। त्यागस्य भूषणं, नम्रतायाः भूषणं, वाण्याः भूषणं, वीरतायाः भूषणं, वृत्तेः भूषणं, पुनः ज्ञानस्य भूषणं। एतानि तस्य आभूषणानि सन्ति। केवलं स्वर्ण द्वारा निर्मितानि आभूषणानि तस्य कृते न सन्ति इति भावः।